अनन्तरायाय सर्वस्तवादिरात्र उत्तममहर्भवति सर्वस्याप्यै सर्वस्य यत्यै सर्वमेव वेदात् भवति सर्वं जयते पश्यति पौत्रं प्रजया योगेन एवं वेद श्रेष्ठानि श्रेष्ठानि द्रव्याणि द्रव्याणि देहि चित्तिं दक्षस्य सुभगत्वमस्मि सुभगत्वमिति सुभगात्वम् अस्मीत्यस्मि पूर्णं वरिष्ठम् अरिष्टं तनूनां स्वात्मानं राजसुदिनत्वं सुदिनत्वमन्धात् सुदिनत्वमिति सुदिनात्वम् अन्धाय महते सौभागाय सत्यं सत्यं तेषाभ्यां महिमानाम् इन्द्रियमिति इन्द्रियम् अस्मान्सु इन्द्रावरुणा घृतश्च्युतस्त्रिभिः स्त्रिभिः स्वात्तेभिरवदं सुभत्पति पति इति पति एष विश्ववित्पवते मनीषी सोमो विश्वस्य भवानस्य राजेति राजा द्रप्साङ्गे रजन् विदधेष्विन्दोः इन्दुर्वी वारमव्यं समयाति अतियाति यातीति याति